देवाय आचमन्यकं समर्पयामि। उपचारमिमं देव गृहाणं परमेश्वर तव पूजा करिष्यामि। मानस्य कल्याण हेतवे ओम देवीप्यमानो कस्तूरिका गन्धमयेन युक्तं विभिन्न पुष्पैरमुदायिते पुष्पे अभ्यर्च्य गंगा गोदावरी देवा पयोसी नर्मदा जले तानि पूजिमया दत्तं गृहाणं परमेश्वर। ओम सहस्रश्रीषा ओम सहस्रश्रीषा पुरुषः पुरुषाय वेदं सर्वं तद्भूतं तत्समापनं आदशभूतानि समर्पयामि। उपचारमिमं देव गृहाणं परमेश्वर तव पूजा करिष्यामि। मानस्य कल्याण देवीप्यमानो नयनाभिरामं कस्तूरिकागन्धे क्षीरदेव ओम कामधेनु समुद्भूता समेषा पुष्टिकारिका मोणापहारिका दिव्या सानतं पत्तिगुह्यतं ओम नमः विष्णवे नमः। अर्पणीय ओम हेतुदेव ओम पय पृथिव्या पौधिषु पौधिबंदरिके पयोधा पयोसतिं सन्तमयं अय महारुद्राय देवाधिदेवराजो कर्म कर्मदाता वयसानं समर्पयामि नमः। अय महारुद्र यजमान समस्त भयनाच करो शत्रुख्य बम बम बोले हर हर महादेव सोमनाथेश्वराय। ओम महारुद्र वयसानं समर्पयामि नमः। हे महारुद्र अंगसी देवी प्रसाद समत विघ्न नाश करो सपरिवारं करो चिंता करते धार्य करो बम बम बोले हर हर महादेव। ओम आपहितामर्भवतानो देव धातुं महिरणाय चक्षुषे जोब सिमो तमो रस तस्वादा आपोचन यथाचन। ओम नमो देवी प्रमाणो नयनाभिरामं कस्तूरिका ओम देवी प्रमाणो नयनाभिरामं इति पुष्पे अभ्यर्च्य धैर्य ओम दधिक्रामणोकारी सुर ससुराभिणो सुराभिणो मुखं प्रणयागु सतारित अय महारुद्राय देवा देव अय महारुद्राय देवाधिदेवराजो कर्म कर्मदाता काल काल तधिष्ठानं समर्पयामि। अय महारुद्राय देवाधिदेवराजो कर्म कर्मदाता दधिष्ठानं समर्पयामि नमः। अय मा यजमान समस्त चक्रम करो भयनाथ करो शत्रुक्षय करो चिंता करते धाते बम बम बोले हर महादेव शिव शंभो। भिडजे सेड पळू अंग आपण एक हां दे दे हातमध्ये सेड पळू ते फुलं सेड ओंग आपण त्यावर होता नव दे धातन महिरणाचे कुसे जो आपो जन यथाचन फटाफट एपडू थो ना याडू थो याडू ओम नमो भगवते वासुदेवाय उपचारमिमं देव गृहाणं परमेश्वर तव पूजा करिष्यामि। मानस्य कल्याण ओम देवी प्रमाणो नयनाभिरामं कस्तूरिका गन्धमयेन युक्तं विभिन्न पुष्पैरनुधावयति पुष्पे अभ्यर्च्य यद्य ओम तेजसी प्रदास्यामि सानर्थं प्रतिगुह्यतां अय महारुद्राय घृतस्नानं समर्पयामि। अय कर्म कर्मदायको काल काल महाकाल महारुद्रेश्वर समर्पयामि। देवधातनो महिरणाय चक्षुषे जोग सिमतनापो तनयथा ओम उपचारमिमं देव गृहाणं परमेश्वर कल्याण ओम देवी प्रमाणो नयनाभिरामं नयनाभिरामं।